श्रीमते वासुदेवाय। अथ चतुर्दशोऽध्यायः। स होवाच य एष देहात्ममानिनां सत्त्वादिगुणविशेषविकल्पित कुशलाकुशलसमवहार विनिर्मित विविध देहाबलिभिर्वियोग संयोगाद्यनादि संसारोऽनुभवस्य द्वारभूतेन षडिन्द्रियवर्गेण तस्मिन् दुर्गाधवदशगुमे ध्वन्यापतित ईश्वरस्य भगवतो विष्णोर्वशवर्तिन्या मायया जीवलोकोऽयं यथा वडिक्सार्थोऽर्थपरः स्वदेहे निष्पादितकर्मानुभवः श्मशानवदशवतमायां संसाराटव्यां गतो नाद्यापि विफलबहुप्रतियोगे हस्तत्तापोपशमनीं हरिगुरुचरणारविन्दमधुकरानुपदवीमवरुन्धे यस्यामुह वा एते षडिन्द्रियनामानः कर्मणादस्यव एव ते तद् यथा पुरुषस्य धनं यत् किञ्चित् धर्मौपैकं बहुकृच्छाधिगतं साक्षात् परं पुरुषाराधनलक्षणो योऽसौ धर्मस्तं तु साम्पराये उदाहरन्ति तद्धर्म्यं धनं दर्शनस्पर्शनश्रवणा स्वादनावघ्राणसङ्कल्प व्यवसाय गृहग्राम्योपभोगेन कुनाथस्याजितात्मनो यथा सार्थस्य विलुम्पन्ति अथो च यत्र कौटुम्बिका दारापत्यादयो नाम्ना कर्मणा वृकशृगाला एवानिच्छतोऽपि कदर्यस्य कुटुम्बिन् ओरडकवत्सरक्षमाणं मिसुतोऽपि हरन्ति यथा ह्यनुवत्सरं कृष्यमाणमप्यदग्धबीजं क्षेत्रं पुनरेवावपनकाले गुल्मतृणविरुद्धिर्गह्वरमिव भवत्येवमेव ग्रहाश्रमः कर्मक्षेत्रं यस्मिन्न हि कर्माण्युत्सीदन्ति यदयं कामकरण्ड एष आवसथः तत्र गतो दंसमसकसमापसदैर्मनुजैः शलभशकुन्ततस्करमूसिकादिभिरुपरुध्यमान बहिः प्राणः क्वचित् परिवर्तमानोऽस्मिन्नध्वन्यविद्या कामकर्मभिरुपरक्तमनसानुपपन्नार्थं नरलोकं गन्धर्वनगरमुपपन्नमिति मिथ्यादृष्टिरनुपश्यति तत्र च क्वचिदातपोदकनिभानविषयानुपधावति पानभोजनव्यवायादिव्यसनलोलुपः क्वचिच्चाशेषदोषनिषदनं पुरीशविशेषं तद्वर्णगुणनिर्मितमतिः स्ववर्णमुपादितसत्यग्निकामकातर एवोन्मुखपिशाचम् अथ कदाचिन्निवासपानीय द्रविणाद्यनेकात्मोपजीविना विनिवेश एतस्यां संसाराटव्यामितस्ततः परिधावति क्वचिच्च वात्योपम्यया प्रमदयारोहमारोपितस्तत्काले रजसा रजनीभूत इवासाधुमर्यादो रजस्वलाक्षोऽपि दिग्देवता अतिरजस्वलमतिर्न विजानाति क्वचित् सकृदवगतविषयवैतथ्यः स्वयं पराभिध्यानेन बिभ्रंसितस्मृतिस्तयैव मरीचित्तोयि प्रायांस्तानेवाभिधावति क्वचिदुलोकजिल्लेष्वन् वदति परुशरभसाटोपं प्रत्यक्षं परोक्षं वा रिपुराजकुलनिर्भत्सितेनातिव्यथतकर्णमूलहृदयः स यदा दुग्धपूर्वसुकृतस्तदा कारस्करकाकतुण्डाद्यपुण्यद्रुमलता विशोदपानव दुभयार्थशून्यद्रविडाञ्जीवन्मृतान् स्वयं जीवनम्रियमाण उपधावति एकदा सत्प्रसङ्गान्निकृतमतिर्व्युदकस्रोतस्खलनवदुभयतोऽपि दुःखदं पाखण्डमभियाति यदा तु परबाधयान्त आत्मनेनोपनमति तदा हि पितृपुत्रवर्हिस्मतः पितृपुत्रान् वा स खलु भक्षयति क्वचिदासात्यग्रहं दाववत्प्रियार्थ विधुरमसुखोदरकं शोकाग्निना दह्यमानो व्रसं निर्वेदमुपगच्छति क्वचित् कालविस्मृतिराजकुलरक्षसा बृहत्प्रियतमधनासुः प्रमृतक इव विगतजीवलक्षण आस्ते कदाचिन् मनोरथोपगतपितृपिता महाद्यसत्सदिति स्वप्ननिवृत्तिलक्षणमनुभवति क्वचित् ग्रहाश्रमकर्मचोदनातिभरगिरिमारुरुक्षमाणो लोकव्यसनकरसितमनाः कण्टकशर्कराक्षेत्रं प्रवसन्निवसीदति
क्वचिच्च दोषहेन कायाभ्यन्तरवह्निना गृहीतसारः स्वकुटुम्बाय क्रुध्यति स एव पुनर्निद्रा जगर्गृहीतोऽन्धे तमसि मग्नः शून्यारण्य इव शेते नान्यत् किञ्चन वेद सब एवापविद्धः कदाचिद् भग्नमान् दष्टो दुर्जनदन्दशोकैर्लब्धनिद्राक्षणो व्यथित हृदयेनानुच्छीयमाण विज्ञानोन्धकूपेन्धवत् पतति कर्हि स्म चित्काममधुलवान् विचिन्वन् यदा परदारपरद्रव्याण्यवरुन्धानो राज्ञा स्वामिभिर्वा निहतः पतत्यपारे निरये अथ च तस्मादुभयथापि हि कर्मास्मिन्नात्मनः संसारावपनमुदाहरन्ति मुक्तस्ततो यदि बन्धाद्देवदत्त उपाच्छनत्ति तस्मादपि विष्णुमित्र इत्यनवस्थितिः क्वचिच्च शीतवाताद्यनेकाधि दैविकभौतिकात्मीयानां दशानां प्रतिनिवारणे कल्पो दुरन्तचिन्तया विषण्ण आस्ते क्वचिन्मिथो व्यवहरन् यत् किञ्चिद्धन्मन्येभ्यो वा काकिणिकामात्रमप्यपहरन् यत् किञ्चिद्वा विद्वेषमेति वित्तशाठ्यात् अध्वन्यमुस्मिन्निम उपसर्गास्तथा सुखदुःख रागद्वेषभयाभिमान प्रमादोन्मादशोकमोहलोभ मात्सर्येर्ष्यावमान क्षुत्पिपासादिव्याधिजन्मजरामरणादयः क्वापि देवमायया स्त्रिया भुजलतोऽपि गूढः प्रसकन्न विवेकविज्ञानो यद्विहारगृहारम्भाकुलहृदयस्तदाश्रयावसक्तसुतदुहित्री भासितावलोकविचेष्टितापहृदय आत्मानमजितात्मा पारेन्धे तमसि प्रहिणोति कदाचिदीश्वरस्य भगवतो विष्णोश्चक्रात् परमाण्वादिद्विपरार्धापवर्गकालोपलक्षणात् परिवर्तितेन वैसारहसा हरत आवृहमित्रणस्तम्भादीनां भूतानां निमिषतो मिषतां वित्रस्तहृदयस्तमेवेश्वरं कालचक्रनिजायुधं साक्षाद् भगवन्तं यज्ञपुरुषमनादृत्य पाखण्डदेवताः कङ्कग्रध्रबकवटप्राया आर्यसमयपरिहृताः साङ्केत्येनाभिधत्ते यदा पाखण्डिभिरात्मवञ्चितैस्तैरुरुवञ्चितो व्रह्मकुलं समावसंस्तेषां शीलमुपनयनादिश्रौतस्मार्तकर्मानुष्ठानेन भगवतो यज्ञपुरुषस्याराधनमेव तद्रोचयन् शूद्रकुलं भजते निगमाचारे शुद्धितो यस्य मिथुनी भावः कुटुम्बभरणं यथा वानरजातेः तत्रापि निरवरोधः स्वैरेण विहरन्नतिकृपणबुद्धिरन्योन्यमुखनिरीक्षणादिना ग्राम्यकर्मणैव विस्मृतकालावधिः क्वचिद्रुम्बदैहिकार्थेषु ग्रहेषूरंस्यन्यथा वानरः सुतदारवत्सलो व्यवायक्षणः एवमध्वन्यवरुन्धानो मृत्युगजभयात्तमसि गिरिकन्दरप्राये क्वचिच्छीतवाताद्यनेकदैविकभौतिकात्मीयानां दुःखानां प्रतिनिवारणे कल्पो दुरन्तविषयविसर्ण आस्ते क्वचिन्मिथो व्यवहरन् यत् किञ्चिद्धनमुपि याति वित्तसाठ्येन क्वचिच्छीडधनः शय्यासनाशनाद्युपभोगविहीनो यावदप्रतिलब्धमनोरथोपगता दाने वसतमतिस्ततस्ततोऽवमानादीनि जनादभिलभते एवं वित्तव्यतिसङ्गविवृद्धवैरानुबन्धोऽपि पूर्ववासनया मिथ उद्वहत्यथापवहति एतस्मिन् संसाराध्वनि नानाक्लेशोपसर्गवाधित आपन्नविपन्नो यत्र यस्तमुह वावेतरस्तत्र विसृज्य जातं जातमुपादाय शोचन् मुह्यन् विव्यद्विवदन् क्रन्दन् संहस्यन् गायन् नह्यमानः साधुवर्जितो नैवावर्ततेऽद्यापि यत् आरब्ध एष नरलोकसार्थो यमध्वनः पारमुपदिशन्ति यदिदं योगानुशासनं न वा एतदवरुन्धते यन्यस्तदण्डा मुनये उपशमशीला उपरतात्मानः समवगच्छन्ति यदपि दिग्विजयनो यज्ञनो ये वै राजर्षयः
किं तु परं रधे सैरन्नस्यामेव ममेयमिति कृतवैरानुबन्धायां विसृज्य स्वमुपसंहताः कर्मवल्लीमवलम्ब्य तत् आपदः कथञ्चिन्नरकाद्विमुक्तः पुनरप्येवं संसाराध्वनिवर्तमानो नरलोकसार्थमपि याति एवमपरिगतोऽपि तस्येदमुपगायन्ति आर्षवस्येह राजर्षिर्मनसापि महात्मनः नानुवर्त्मार्हति नृपो मक्षिकेव गरुत्मतः यो दुस्त्यजान्दारसुतान् सुहृद्राज्यं हृदि स्पृशः जहौ युवैव मलवदुत्तमश्लोकलालसः यो दुस्त्यजाञ्छति सुतस्वजनार्थितारान् प्रार्थ्यां श्रियं सुरवरैः सदयावलोकां नैच्छन्नपस्तदुचितं महितां मधुत्विट् सेवानुरक्तमनसां भवोऽपि फल्गुः यज्ञाय धर्मपतये विधिनैपुणाय योगाय साङ्ख्यशिरसे प्रकृतीश्वराय नारायणाय हरये नम इत्युदारं हास्यन् मृगत्वमपि यः समुदाजहार य इदं भागवत्सभाजिता वदात गुणकर्मणो राजर्षिर्भरतस्यानुचरितं स्वस्त्ययन्मायुष्यं धन्यं यशस्यं स्वर्ग्यापवर्ग्यं वानुषडोत्याख्यास्यत्यभिनन्दति च सर्वा एवास्य आत्मन् आसास्ते न काञ्चन परत इति। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भरतोपाख्याने पारोक्षविवरणं नाम 14 श्रीकृष्णार्पणमस्तु।